श्रीगुरुभ्यो नमः। हरिः ओम्। एव त्वाम् इन्द्र वज्रिन्न अत्र विश्वे देवासाः सुहवासः उमाः महाम् उभे इति रोदसी इति वृद्धं विश्वं निः एकम् इत वृणते वृत्रहत्ते अव असृजन्त जिव्राजः न देवाः भुवाः सम्राट् इन्द्र सत्ययोनिः प्रवर्तनीः अरदः विश्वधेनाः अतृप्नवन्तं विज्ञातम् अबुद्ध्यम् अबुध्यमानं सुसुपानम् इन्द्र सप्त प्रतिप्रवताः आशयानम् अहिं वज्रेण वीरिणाः अपर्वन् अक्षोदयत् शवासा क्षाम बुद्धं वाह न वाताः तवीषिभिः इन्द्राः दृढानि औभ्नात् उशमानः ओजाः अव अभिनत् कुकुभाः पर्वतानाम् अभिप्रदद्रुः जनाजः न गर्भं रथाः इव प्रजजुः साकम् अद्राजः अतर्पजः विसृताः उब्जः ऊर्मीन् त्वं व्रतान् अरिणाः इन्द्र सिन्धून् त्वं महीं अवनिं विश्वधेनां तुर्वीताय वैयाय क्षरन्तीम् अरमजः नमसा एजात अरणाः सुतरणान् अकृणोः इन्द्र सिन्धून् पर अग्रुवाः नभन्वाः न वक्वाः धस्राः अपिन्वत् युवतीः ऋताज्ञाः धन्वानि अज्रान् अपृणक तृषानान् अधोक इन्द्राः स्तर्याः दं सोपत्नीः पूर्वीः उषसाः शरदाः च गूर्ताः वृत्रं जघन्वान् असृजत् विसिन्धून् परिस्थिताः अतनत् बद्बधानाः सीराः इन्द्राः स्रवीतवे पृथिव्या वम्रीभिः पुत्रम् अग्रवाः अदानं निवेशानात् हरिवः आजबर्थ वि अन्धः अक्षत अहिं ददानः निःभूत उखचित् सम् अरन्त पर्व प्रते पूर्वाणि करानानि विप्र विद्वान् आह विदुष करांसि यथा यथा प्रश्नानि स्वगूर्ता अपांसि राजन् नर्या अविवेशी यथा नर्या अविवेशीः आनः इन्द्राः दूरात् आनः आसात् अभिष्टिकृत अवासे जासत् उग्रः ओजिष्ठेभिः नृपतिः वज्रबाहुः समगे समत् सूत्रवणिः प्रसन्योन् हरिभिः यातो अच्छ अर्वाचीनः अवासे राधासे च तिष्ठाति वज्री मघवा विरप्षि इमं यज्ञम् अनु नः वाज सातो इमं यज्ञं त्वम् अस्माकम् इन्द्र पुरः दधात् सनिष्यसि कर्तुं नः श्वग्नि एव वज्रिन्न सनगे धनानां त्वजा वजम् अर्यः आजिं जरेम उशन्न उङ्गितिसु नः सुमनाः उपाके सोमस्य नु सूतस्य सुधावः पाः इन्द्र प्रतिभृतस्य मध्वाः सम् अन्धासा ममधः पृष्ठेन वीयः रदप्षे ऋषिभिः नवेभिः वृक्षः न पक्वः सृण्याः न जेता वीयः रदप्षे ऋषिभिः नवेभिः वृक्षः न पक्वः सृण्याः न जेता मर्याः न योषाम् अभिमन्यमानः अच्छ विवक्मि पुरुहूतम् इन्द्रं गिरिः न जः स्वत्तवान् ऋष्वः इन्द्राः सनात् येव सहसे जातः उग्रः आदर्ता वज्रं स्थवीरं न इव कोशं पशूना निकृष्टं न यस्य वर्ता जनुषानु अस्ति न राधा सह मरीता मुखस्य उत ववृषाणः तविषि वः उग्र अस्मभ्यं दद्धि पुरुहूत राजः ईक्षे राजः क्षयस्य चर्षणीनाम् उत व्रजम् अपवर्ता असि गोनां शिक्षा नरः संमिथेषु प्रहावान् वस्वाः राशिम् अभिनेता असि भूरिं कजा तत् शिन्वे शच्चा शचिष्टः जजा कृणोति मुहुः काचित् ऋष्वः पुरो दाशुष विच्चाष्टः अम्हाः अथ दधाति द्रवीणं दरिद्रे मा नः मर्जीः आभर दद्धि तत् नः प्रदाशुष याता वे भूरि यत् ते नव्य प्रदाशुष दाता वे भूरि यत् ते नव्ये देष्णे शस्ते अस्मिन् ते उक्थे प्रब्रवाम वजम् इन्द्र स्तवन्ताः यत् नः इन्द्राः जुजुषे यत् च वष्टि तत् नः महान् करति शुष्मी आचित् ब्रह्मस्तवमं मघवा सोमम् उक्था यः अश्मानं शवासा बिभ्रात् एति वृषा वृषन्धिं चतुः अश्रिम् अस्यन् उग्रः बाहोभ्यां नृत्तामः शचीवान् शिगे पुरुष्णीम् उषमानः ऊर्णां यस्याः पर्वाणि सख्याय विव्ये यः देवः देवतामः जायमानः महः वाजेभिः महद्भिः च शुष्मीः ददानः वज्रं बाह्वोः उशन्तं द्याम् अमेन रेजगत् प्रभूम विश्वा रोधांसि प्रवताः च पूर्वीः द्यौः ऋष्वात् जनीमन् रेतित क्षाः आ मातरा भराति शुष्मी आ गोः नृपत परिज्मन् नोनुवन्त वाताः तातु ते इन्द्र महतः महानि विश्वेषु इत सवानेषु प्रवाच्य यत् शूरधृष्णो इति धृषता दधृष्वान् अहिं वज्रेण शवासा अविवेशीः सत्यात् विष्णुम्ना विश्वा प्रधेनवाः सिस्रते वृष्णाः ऊध्नाः
अथ तत् विषमनः भियानाः प्रसिन्धावः च वासा चक्रमन्त अत्र अहते हरिभाताः उङ्गिति देवीः अवाहभिः इन्द्रस्तवन्तः ससारः यत् सीम् अनुप्रमुचः बद्बधानाः दीर्घाम् अनुप्रसीतिं सिन्धयद्भिः पीळे अंशुः मद्याः न सिन्धुः आत्पाशमी शशमानस्य शक्तिः अस्मद्राकशिशुचानस्य यम्याः आशुः न रश्मिं तवे ओजासं गोः अस्मेति वरिशिष्टाकुनिः ज्येष्ठा नृम्णानि सत्रा सहुरे सहांसि अस्मभ्यं वृत्रासु हनानि रन्धि जहिवधाः वनुषाः मर्त्यस्य अस्माकं मिते शोषणिः त्वम् इन्द्र अस्मभ्यं चित्रान् उपमाहि वाजान् अस्मभ्यं विश्वाः इशनः पुरं धीः अस्माकं सोमघवन् बोधि गोदाः कथा महाम् अभृतत् कस्य होतुः यज्ञं जुषानः अभि सोमम् ऊधाः पिबन् उशानः जुषमानः अन्धाः ववक्षे ऋष्वः शुचते धनाय कः अस्य वीरः सदमादम् आपसम् आनं च सुमतिभिः कः अस्य कत अस्य चित्रं चिकिते कत ऊती वृधे भवत् शशमानस्य यज्ञोः कथा शृणोति हूयमानम् इन्द्रः कथा शृण्वन् अवासाम् अस्य वेद काः अस्य पूर्वीः उपमातजः कथा एनम् शशमानः अस्य नशात् अभिद्रवीणं दीध्यानः देवः भुवत् न वेदाः मेरतानां नमः जगृह्वान् अभियत जुजोषत कथाकत अस्याः उषसाः उष्टो देवः मृतस्य सख्यं जुजोष कथाकत अस्याः उषसाः कथाकत अस्य सख्यं सखेभ्यः ये अस्मिन् कामं सुविजं ततस्रे किम् आत अमत्रं सख्यं सखेभ्यः कदा नूते भ्रात्रं प्रब्रवाम शिगे सुदृशाः वपुः अस्य सर्गाः स्वाहा न चित्रतामम् इषे आगोः दृहं जिघां सन् धरसम् अनिन्द्रां ते तिक्ते तिग्मा तुजसे अनीका ऋणाचित यस्य ऋणजानः उग्रः दूरे अज्ञाताः उषसाः बबाधे ऋतस्य हि श्रुधाः सन्ति पूर्वीः ऋतस्य धीतिः वृजनानि हन्ति ऋतस्य श्लोकाः बधिरात् दर्दकर्णा बुधानः शुचमानः आयोः ऋतस्य धृढाधुर्णानि सन्ति पुरूणि चन्द्रावपुषे वपुंषि ऋतेन दीर्घं विशनन्त पृक्षाः ऋतेन गावाः ऋतम् आविवेशः ऋतम् एमानः ऋतम् इत बनोति ऋतस्य शुष्माः तजाः उङ्गिति गव्यः ऋताजा पृथ्वीति बहुलेति गभीरेति ऋताजा धेनु इति परमेति दुहाते इति का स्तुतिः शवासः सोनम् इन्द्रम् अर्वाचीनं राधासे आववर्तत दधिः हि वीरः गणते वसूनि सः दधिः हि वीरः गणते वसूनि सः गोपातिः निःसिधां नः जनासः सः वृत्र हत्ते हव्याः सः ईड्याः सः स्तोतः इन्द्राः सत्यराधाः सः यामन् आमघवामर्त्याय ब्रह्मण्यते सुस्साय ऋक्वांसाः तन्वाः कन्वतत्रां मितः यत् त्यागम् उभयाः सः अग्मन् नराः तौकस्य तनाजस्य सातौ कृतो यन्ति क्षितयाः योगे उग्र आशुषाणासाः मितः अर्ण सातौ संयत विशाः अवावर्तन्त युध्माः आतैत नेमे इन्द्रयन्ते अभीके आतैत हनेमे इन्द्रियं यजन्ते आतैत पक्तिः पुरोळाशं ऋच्चात् आतैत सोमाः वीपपृच्छात् असस्वीन आतैत जुजोष वृषभं यजद्धि कृणोति अस्मि वरीवहायः इत्था इन्द्राय सोमम् उशते सुनोति सध्रीचीनेन मनसा अविवेनं तम् इत सखाजं कृणुते समतत्सो यः इन्द्राय सुनवाम इति आह नरे नरे यः इन्द्राय सुनवात सोमम् अद्य पचात् पक्तिः उत भृज्जाति धानाः प्रतिमनायोः उचथानि हर्यन् तस्मिन् ददत् वृषानं शिष्मम् इन्द्राः यदा स मर्यं वि अचेत् दीर्घा दीर्घं यत् आजिम् अभि अख्यात् अर्घः अचिक्रतत् वृषानं पत्नी अच्छ द्रोणे आनि सीतिं सोमसुतभिः भूयासा वस्त्रम् अचरत् कनीयः अविक्रीतः अकानिशं पुनः यन् सः भूजासा कनीयः न अधिरेचीत् दीनाः दक्षाः विदुहन्ति प्रवानं कः इमं दशभिः मम इन्द्रं क्रीणाति धेनुभिः यदा वृत्राणि जङ्घानत अथ एनं मे पुनः ददत् कः अद्य नरिगाः देवकामः उशन्न इन्द्रस्य सख्यं जुजोष कः वहामहे अवासे पार्याय समिद्ध अग्नौ सत सोमः ईट्टे कः ननाम वचासा सौम्याय मनायुः वा भवति वस्ते उस्राः कः इन्द्रस्य युज्यं कः सखे त्वं कः भ्रात्रं वष्टिकवजे कः ऊति कः देवानाम् अवाह अद्य हृणीते कः आदित्यान् अदितिं ज्योतिः ईट्टे कस्य अश्विनौ इन्द्राः अग्निः सतस्य अंशोः पिबन्ति मनसा अविवेनं तस्मै अग्निः भारातः शतमानं सतज्योक पश्चात् सूर्यम् उत्चरन्तं यः इन्द्राय सुनवाम इति आह नरे नरिकाय नृत्तामाय नृणां न तं जनन्ति बहवः न दभ्राः उरु अस्मै अदितिः शतमानं सत्
प्रियः सुकृत प्रियः इन्द्र मनायुः प्रियः सुप्र अभिः प्रियः अस्य सोमी सुप्र अव्यः प्राशुषाट येषः वीरः सुस्वेः पक्तिं कुणते केवला इन्द्रः न असुस्वेः आपिः न सखा न जामिः दुःप्र अव्याः अवहन्ता इत अवाचः न रेवता पनिना सख्यम् इन्द्राः असुन्वता सुतपाः संगुनीते आ अस्य वेदाः खिदति हन्ति नग्नं विसुस्वाजे पक्तुजे केवलः भूत् इन्द्रं परे अवरे मध्यमासाः इन्द्रं यान्ताः अवसितासः इन्द्रं क्षियन्ताः उत युध्यमानाः इन्द्रं नराः भाजयन्ताः हवन्ते अहं मनोः अभवं सूर्याः च अहं कक्षीवान् ऋषिः अस्मि विप्राः अहं भूमिम् अददाम् अहं कुत्सम् आर्जनेयं नीरिञ्जे अहं कविः उशना पश्यत अहं भूमिम् अददाम् आर्याय अहं वृष्टिं दाशुषे मर्त्याय अहम् अपः अनयं वापशानाः मम देवासाः अनुकेतम् आयन् अहं पुराः मन्दसानः वि ऐरं नव साकं नवतिः शम्बरस्य शततमं वेश्यं सर्वतादिवाः दासम् अतिथे ग्वं यत् आवं प्रसूसः वेभ्यः मरुतः विः अस्तु प्रश्येनः शेनेभ्यः आशुपत्ता अचक्रया आगत सधगा सुपर्णः हव्यं भरत मन वे देवजुष्टं भरत यदि विः अतः वेवीजानः पथा उरुणा मनाः जवाः सर्जि तूयं यजो मधुना सौम्येन उत श्रवः विविधे शेनः अत्र जीपी शेनः ददमानः अंशं परापतः शकुनः मन्त्रं मदं सोम भरत दद्रहाणः देववान् दिवः अमुष्मात् उत्तरात् आदाय शेनः अभरत सोमं सहस्रं सवान् अयुतं च साकम् अत्र पुरं धिः अजहात् अरातीः मदे सोमस्य मूराः अमूरः गर्भेनु सन् अनु येषाम् अवेदम् अहं देवानां जनीमानि विश्वा शतं मा पुरः आजासीः अरक्षन् अधः शेनः जवसानिः अदीयं न घसः माम् अपजोषं जपर अभीयम् आस तक्षसा वीर्येण ईर्मा पुरं धिः अजहात् अरातीः उत वातान् अतरत शोषुवानः अवायत शेनः अस्वानीत अध द्योः वीयत यदि वा अतः ऊहुः पुरं धिं सृजत यत् अस्मै अवह क्षिपत जां कृशानुः अस्ता मनसा भुरन्यन् ऋजिप्यः यीम् इन्द्रवतः न भुज्यं शेनः जभार बृहतः अधीस्नोः अन्तरिति पतत् पतत्रि अस्य पर्णम् अध यामानि प्रसीतस्य तत् वेरितिवेः अध श्वेतं कलशं गोभिः अक्तम् पिप्यानं मघवा शुक्रम् अन्धाः अध्वर्यभिः प्रयातं मद्धाः अग्रम् इन्द्राः मदाय प्रतिधत पिबद्धि शूराः मदाय प्रतिधत पिबद्धि युजातव तत् सोम सख्ये इन्द्राः अपहमन वे श्रुताः करितीकः अहन् हिम् अरीणात् सप्त सिन्धून् अभृणोत् अपि हिता इव खानि ता युजानि खितत् सूर्यस्य इन्द्राः चक्रं सहसा सद्यः इन्दो इति अधिस्नुना बृहता वर्तमानं महः द्रुहः विश्व आयुधादि अहन् इन्द्राः अदाहत् अग्निः इन्दो इति पुरादस्यून् मध्यन्दीनात् अभीके दोगे द्रोणे कृतान् यातां पुरु सहस्रा शतमानि बृहीत् विश्वस्नात् सीम् अधमान् इन्द्रदस्यून् विशाः दासीः अकृणोः प्रशस्ताः अबाधेताम् अमृणतं निशत्रून् अविन्देताम् अपच्युतिं वधत्रीः एव सत्यं मघवाना जीवं तत् इन्द्राः च सोम ऊर्वम् अश्व्यं गोः आदर्दतम् अपि इतानि अश्ना ऋचतुः क्षाः चित् तदृताना आनः स्तुतः उपवाजेभिः ऊती इन्द्र जाहि हरिभिः मन्दसानः चितः चित् अर्यः सवाना पुरूणि आङ्गूषेभिः गणानः सत्यराधाः आहि स्म जाति नर्याः चिकित्वान् हूजमानः सोत्रेभिः उपयज्ञं अश्वाहाजः अभिरुः मन्यामानः स्वानेभिः मदाति संहवीरैः शवजायितस्य कर्ण सुस्वानेभिः मदाति संहवीरैः शवजायितस्य कर्णा वाजगद्धिः जुष्टाम् अनुप्रादिशं मन्दगद्धिः ववृषानः राधा सेतु विश्वान् करत् नः इन्द्राः सुतीर्था अभाजं च अच्छायः गन्ता नाधामानम् ऊती इत्था विप्रं हवामानं गृणन्तम् उपात्मनि दधानः धुरि आशून् सहस्राणि शतानि वज्रबाहुः ता ऊतासः मघवन्न इन्द्र विप्राः वजं ते स्याम सूर्याः गुणन्ताः भेजानासाः बृहतद्देवस्य राजः कायस्य दावने पुरुक्षोः न किः इन्द्र तत् उत्तरः न जायान् अस्ति वृत्रहन् न किः एव यथा तं सत्राते अनुकृष्टजाः विश्वा चक्रा एव ववृतुः सत्रा महान् अशेषतः विश्वे च न इत अनाता देवासाः इन्द्र युजुदुः यत् हा नक्तम् आ अतीरः
यत्र उत बाधितेभ्यः चक्रम् उत्साय युध्याते मुषायः इन्द्र सूर्यं यत्र देवान् ऋघायतः विश्वान् अयुध्यः एकाः इत त्वम् इन्द्र पनून् अहन् यत्र उत मर्त्याय कम् अरीणाः इन्द्र सूर्यं प्र आवः शचीभिः एताशं किम् आत उत असि वृत्र अहन् मघवन्न मन्युमतत्तामः अत्र अह दानम् आ अतिरः एतत् घ इत उत वीर्यम् इन्द्र चकर्थ पुंस्यं स्वयं यत् हनादिवं वधीः दुहितरं दिवः दिवः चित् घ दुहितरं महान् महीयमानाम् उषसं इन्द्र संपिनक अप उषाः अनसः सरत संपिष्टात् अह बिभ्षि नीयत सीं शिष्णतात वृषा एतत् अस्याः अनाहाशिके संपिष्टं विपाशी आ ससार सीं परावतः उत सिन्धुं बाल्यं तस्थानाम् अधीक्षमि परिस्थाः इन्द्रमाजजा उत शुष्णस्य धृष्णया प्रमृक्षः अभिवेदानं पुराः यत् अस्य संपिनक उत दासं कोलित्तरं बृहतः पर्वतात् अधि अव अहन्न इन्द्र शम्बारम् उत दासस्य वर्चिनः सहस्राणि शता अवधीः अधि पञ्च प्रधीन इव उत त्यं पुत्रम् अग्रवाः परावृक्तं शतक्रतुः उक्थेषु इन्द्राः अभजत उत त्या सद्यः आर्या सरयोः इन्द्र पार उत त्या सद्यः उत त्या तुर्वशायुधु इति अस्नातारा शचीपतिः इन्द्राः विद्वान् अपारगत उत त्या सद्यः आर्या सरयोः इन्द्र पारताः अर्णा चित्ररथा अवधीः अनुद्वाजहिता नजः अन्धं श्रोणं च वृत्रहन् न तत् ते सुम्नम् अष्टावे शतम् अश्मन्न महीनां पुराम् इन्द्राः वि आस्यत् शतम् अश्मन्न महीनां पुराम् इन्द्राः वि आस्यत् दिवाः दासाय दाशुष अस्वापगत दभीताय सहस्रा 30 हतीः दासानाम् इन्द्राः माजजा सः घ इत उत असि वृत्रहन् समानः इन्द्र गोपतिः यः ता विश्वानि चिच्युषे उत नूनं यत् इन्द्रियं करिष्याः इन्द्र पुंस्यम् अद्य न किः तत् आमिनत् वामं वामं ते दुरे देवः ददातु अर्यमा वामं पूषा वामं भगाः वामं देवः करुळति कजानः चित्रः अभवत् ऊती सदा वृद्धः सखा कजा शचिष्ठजा व्रता कः ता सत्यः मदानां मम्मिष्ठः मत्सत् अन्धासः दुर्हाचित् आरुज वसु अभीसु नः सुखीनाम् अविता जरित्रीणां शतं भवासि ऊतिभ्यः अभीनः आवृत्स्व चक्रं न वृत्तम् अर्वतः निगतभिः चर्शनीनां प्राप्ता हि क्रतूनाम् आह पदा इव गच्छासि अभक्षि सूर्ये स च संयत ते इन्द्रमन्यवाः सं चक्राणि दधन्विरे अध त्वे इति अध सूर्ये उत स्म हि त्वाम् आहुः इत मघवानं शचीपते दातारम् अविद्युजम् उत स्म सद्यः इत परिशमानाय सुन्वते पुरोचित मंहसे वसु न हि स्म ते शतं च न राधाः वरन्ते आमुराः न चौत्नानि करिष्यतः अस्मान् अवन्तु ते शतम् अस्मान् सहस्रम् ऊतजः अस्मान् विश्वाः अभिष्टाजः अस्मान् इह वनीश्व सख्याय स्वस्तजे महः राजे दिवित्माते अस्मान् अविद्धि विश्वः इन्द्र राजापरीणसा अस्मान् विश्वाभिः ऊतिभिः अस्माकं धृष्णु अस्मभ्यं तान् अपवृधिवजान् अस्ता इव गोमातः नवाभिः इन्द्र ऊतिभिः अस्माकं धृष्णुजारथाः द्युम्नान् इन्द्र अनपच्युतः गव्युः अश्वयुः ईयते अस्माकम् उत्तमं कृधिश्रवाः देवेषु सूर्य वरिष्ठं द्याम् इव उपरि वृत्रहन् अस्माकम् अर्धम् आगहि महान् महीभिः ऊतिभिः भृमीः चित्रघ सीतुतुजिः आ चित्रचित्रिणीषु आ चित्रं कृणोषि ऊतजे दभ्रेभिः चित्रशिशीजां संहंसि व्राधन्तम् ओजसा सखिभिः ये त्वे इति स च वजम् इन्द्र त्वे इति स च वजं त्वा अभि नोनुमः अस्मान् इत उत अव सहानः चित्राभिः अद्रिवः अनवद्याभिः ऊतिभिः अनादृष्टाभिः आगहि भूयामो इति सोत्वावतः सखाजः इन्द्र गोमातः इजाः वाजाज घृष्वाज त्वं हि एकाः ईशीष इन्द्र वाजस्य गोमातः सहानः गन्धी महीम् इशं न तावरन्ते अन्यथा आगत दित्सासि स्तुतः मघं स्तोत्रेभ्यः इन्द्र गिरवनः अनूषत प्रदावने इन्द्र वाजाज घृष्वाज प्रते वोचाम वीर्यायाः मन्दसानः अरुजः पुराः दासीः अभित्य ताते गृह्णन्ति वेधसाः जानी चकृर्थ पुंस्या सतेषु इन्द्र गिरवनः अविवृसन्त गोतामाः इन्द्र त्वेति स्तोम वहसः
आयेषु धाः वीरवत यशः शश्वताम् असि इन्द्र साधारणः त्वं तं त्वावजं हवामहे अर्वाचीनः वसो इति भव अस्मैति सुमत्स्व अन्धसः सोमानाम् इन्द्र सोमप्पाः अस्माकं त्वामतीनाम् आस्तोमाः इन्द्र यच्छतु अर्वाक आवर्तज हरि इति सह अर्वाक आवर्तज हरि इति सहस्रं व्यतीनां युक्तानाम् इन्द्रम् ईमहे शतं सोमस्य खार्यः सहस्रात् शतावजं गवाम् आच्चवजामसि अस्मात्र राधाः एतुते दशात् कलशानां हिरण्यानाम् अधीमहि भूरिद्दाः असि वृत्रहन् भूरिद्दाः भूरि देहि नहामा दभ्रं भूरि आभर भूरि घ इत इन्द्र दित्ससि भूरिद्दाः हि असि शतः पुरत्राशूर वृत्रहन् आनः भजस्व राधासि प्रते बभ्रूति विचक्षण शंसामि गोत्सनहानपात् मा आभ्यां गाः अनुशिष्यतः कनीनका इव विद्रते नवे द्रुपदे अर्भके बभ्रूति यामेषु शोभेते इति अरं मे उस्रयाम्ने अरम् अनुस्रयाम्ने बभ्रूति यामेषु अस्रुधा प्रर्भुभ्यः हरिः ओम्।